आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं
सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं
पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं
हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं
वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्।
आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं
सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं
वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्णहननम्
एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं
वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं
पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्याद्रावणकुम्भकर्ण हननम् एतद्विरामायणम् आदौ रामतपोवनादिगमनं
हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहिहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्।